मूर्तिर्हि धर्मगृहिणी मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तम् नारायणं नरसखम् महितानुभावम् यज्जन्मनि प्रमुदिताः कृततूर्यघोषा पुष्पोत्करान् प्रववृषुर् नुनुवुः सुरौघाः. Now again let us repeat. मूर्तिर्हि धर्मगृहिणी मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तम् नारायणं नरसखम् महितानुभावम् यज्जन्मनि प्रमुदिताः कृततूर्यघोषा पुष्पोत्करान् प्रववृषुर् नुनुवुः सुरौघाः. Now let us sing line by line slowly. मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तम् मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तम् नारायणं नरसखम् महितानुभावम् नारायणं नरसखम् महितानुभावम् यज्जन्मनि प्रमुदिताः कृततूर्यघोषा यज्जन्मनि प्रमुदिताः कृततूर्यघोषा पुष्पोत्करान् प्रववृषुर् नुनुवुः सुरौघाः पुष्पोत्करान् प्रववृषुर् नुनुवुः सुरौघाः. Now again let us repeat line by line slowly. मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तम् मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तम् नारायणं नरसखम् महितानुभावम् नारायणं नरसखम् महितानुभावम् यज्जन्मनि प्रमुदिताः कृततूर्यघोषा यज्जन्मनि प्रमुदिताः
कृततूर्यघोषा पुष्पोत्करान् प्रववृषुर्नुनुवुस्सुरौघाः पुष्पोत्करान् प्रववृषुर्नुनुवुस्सुरौघाः. Now let us sing the full sloka slowly. मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तं नारायणं नरसखं महितानुभावं यज्जन्मनि प्रमुदिताः कृततूर्यघोषा पुष्पोत्करान् प्रववृषुर्नुनुवुस्सुरौघाः. Now again let us repeat the full sloka slowly. मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तं नारायणं नरसखं महितानुभावं यज्जन्मनि प्रमुदिताः कृततूर्यघोषा पुष्पोत्करान् प्रववृषुर्नुनुवुस्सुरौघाः. Now let us practice how we should sing in the Parayanams. This version will be little bit faster, okay? मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तं नारायणं नरसकं महितानुभावं यज्जन्मनि प्रमुदिताः कृततूर्यघोषाः पुष्पोत्करान् प्रववृषुर्नुनुवुस्सुरौघाः. सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द. गुरुवायूरप्पा चरणम्.